वेंकटपतेर्विष्णु परां प्रेयसी तद्वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी रमणीय गात्रं सुरेन्द्रनाथं सुरपूजितांग्रिं श्रीवेंकटेशं शरणं प्रपद्ये प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुषारस्रवं चैव तन्मूर्त्या शर्करायितं समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिवरूपिणीं। అందరూ ఒకసారి భగవద్ ధ్యానం చేసుకోండి. అలమైన మంగవరద గోవింద గో. ప్రాణాయామ విధానం తెలిసిన వారైతే ప్రాణాయామం చేసుకోండి. మగవాళ్ళు ఆడవాళ్ళు మగవాళ్ళని తగిలితే చాలు. తెలియని వాళ్ళు గాలిని ఒక 3 సార్లు బాగా పీల్చి వదిలేయండి. మనసును ప్రశాంతంగా ఉంచుకొని సంకల్పం చేసుకోండి. సంకల్ప విధానం ప్రాణాయామం చేసిన తర్వాత సంకల్ప విధానం తెలిసిన వాళ్ళు సంకల్ప విధానంలో కూర్చోండి. మాతో పాటు చెప్పగలిగితే చెప్పండి, లేదా స్మరించుకోండి చాలు. మీ యొక్క తల్లిదండ్రులకు, గురువులకు, కులదైవానికి, ఇష్టదైవానికి, అలమేలుమంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి ఒకసారి బాగా నమస్కారం చేసుకోండి, ధ్యానం చేసుకోండి. వందే లక్ష్మీపతిం దేవం శంఖచక్రగదాధరం విద్యామూర్తిం హయగ్రీవం శబ్దార్థజ్ఞానలబ్ధగే అమృతాత్మాదమేఘావం అమృతాహరణం విభుం పాంచరాత్రాగమాచార్యం వందే వైకుంఠభూపరిం విశ్వక్సేనం దరాదార్క్షం భరద్వాజగం కపింజలం వశిష్టాదిమునీన్ వందే పాంచరాత్ర ప్రవర్తకాన్. అస్మద్గురుభ్యో నమః, అస్మత్పరమగురుభ్యో నమః, అస్మత్సర్వగురుభ్యో నమః, అస్మత్పరమేష్టిగురుభ్యో నమః. గురుభ్యశ్చ తద్గురుభ్యశ్చ నమో వాకమదీమహే వృణీమహే చ తత్రాద్యౌ జంపదీ జగదాంపదీ. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వముఖ్యోపశాంతయే. యస్యద్విరదవక్త్రాద్యాః పారిషద్యా పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయేత్. గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్తే శ్రీ శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే అష్టావింశతమే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోర్దక్షిణదిగ్భాగే కృష్ణాకావేర్యోర్మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరే ఉత్తరదిగ్భాగే పద్మసరోవరీ తీర్థసమీపే శుకపురి అగ్రహారే అస్మిన్ వర్తమానే వ్యవహారిక చాంద్రమాణేన ప్రభవాది షష్ఠిశ్రీ విజయాభ్యుదయనామ సంవత్సరాణామధ్యే మంగళకర శోభకృతనామ సంవత్సరే ఉత్తరాయణే శిశిరఋతు మాఘమాసే శుక్లపక్షే అష్టమ్యాం శుభరిరౌ వాసరాః స్థిరవాసరయుక్తాయాం కృత్తికా నక్షత్రయుక్తాయాం శ్రీ విష్ణుయోగ శ్రీ విష్ణుకరణ శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య యజమానస్య గోత్రోద్భవస్య. అందరూ మీ యొక్క గోత్రము, మీ పేరు, మీ తల్లిదండ్రుల పేర్లు, మీ పేర్లు, మీ భార్య పిల్లల పేర్లన్నీ కూడా ఒక్కసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. எல்லாரும் உங்க பேரு நட்சத்திரம் கோத்திரம் உங்க ஆத்துல இருக்கிறவா பெரியவா பேரு உங்க பேரு எல்லாமே ஸ்மரணை பண்ணிக்கோங்க. சொல்ல முடிஞ்சா சொல்லுங்க. மம க்ஷேம ஸ்தைர்ய தைர்ய வீர்ய விஜய அபய
ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధన కనక వస్తు వాహన అభివృద్ధ్యర్థం ప్రాప్తిత లక్ష్మీ చిరకాల సంరక్షణార్థం అప్రాప్తిత లక్ష్మీ ప్రాప్త్యర్థం శ్రీ మహాలక్ష్మ్యాః పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం విశేషతః మీరు ఈ కళ్యాణోత్సవం దేనికోసమైతే సంకల్పించి చేస్తున్నారో ఆ యొక్క కోరికను ఒకసారి స్వామి అమ్మవార్లకు వినవించుకోండి. நீங்கள் எதனால இந்த கல்யாண உற்சவத்தை பண்றீங்களோ அந்த संकल्पத்தை ஒரு வாரி தாயாருக்கு விஞ்ஞாபனம் பண்ணிக்கோங்க. जिस कामना के लिए आप ये कल्याणोत्सव कर रही है उस कामना को एक बार स्मरण कीजिए, माताजी को विज्ञापन कीजिए. చెప్పండి మమ మనోభీష్ట ఫల సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం శ్రీ అలమేల్ మంగా సమేత శ్రీనివాస నిత్య కళ్యాణ మహోత్సవం ఆచార్య అనేన సహాయేన కారయిష్యే. ఒకసారి అందరూ స్వామి అమ్మవారికి ప్రార్థన చేసుకోండి. అలమేలు మంగ వరద గోవిందాకు. ఒక గంట సేపు అమ్మవారి యొక్క కళ్యాణోత్సవ కైంకర్యం జరపబడుతుంది. మీరందరూ భక్తి శ్రద్ధలతో లౌకికమైనటువంటి విషయాలను పక్కన పెట్టి భగవంతుడిపైన ధ్యానం పెట్టి మీ యొక్క కోరికలను లోకక్షేమాన్ని కాంక్షిస్తూ అమ్మవారి సేవలో పాల్గొనండి. నమో వెంకటేశాయ. భగవతో బలేన భగవతో ఓం శ్రీ మహాలక్ష్మీ నమః. నమస్తేస్తు మహామాయే శ్రీపీఠే సురపూజితే சங்கச்சக்கர கதாஹஸ்தே மகாலட்சுமி நமோஸ்துதே. பக்தர்களே, திருச்சானூர் பத்மாவதி திருச்சானூர் பத்மாவதி தாயாருடைய திருக்கல்யாண மகோத்சவம் திருச்சானூர் கோவில் உள்ளே இருக்கும் மண்டபத்திலிருந்து நடைபெற்று கொண்டிருக்கிறது. பகவானை செவித்துக்கொண்டு திருச்சானூர் தாயாருடைய திருக்கல்யாண மகோத்சவத்தை இப்பொழுது நாம் நேரடி ஒளிபரப்பில் சேவித்துக் கொண்டிருக்கிறோம். ஸ்ரீனிவாசனுடைய రెండు వయసులో వస్తుందని చెప్పు. మా వయసే మాకు వస్తుంది. திருச்சானூர் தாயார் பாஞ்சராத்திர ஆகம விதிமுறைப்படி ஆரம்பமாகும் திருக்கல்யாண மகோத்சவத்தை நாம் நேரடி ஒளிபரப்பில் சேவித்துக் கொண்டிருக்கிறோம். విధీషనుతపాదయుగాం జనిత్రి.
महालक्ष्मी नमः। सर्ग महाविभूति वृत्ति प्रकाश नियमावृत्ति बंध मोक्षाः यस्या ತಿರುಚಾನೂರ್ ಪದ್ಮಾವತಿ ತಾಯಾರಡೆ ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. पवित्रवत् पवित्रेण दीद्यते अग्ने कृत्वा कर्तोकं रणो यत्ते पवित्रमत्सि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै वक्वे सनवा वेदवृष्ठाः अयमदन्दसदमाग्रेजो वयज्ञस्यामपदयोरयीणां वैश्वानरस्मभिर्मापुनादो वादप्राणेन श्रीरामयो भोः पृथिवी वैशाभयोभे तदावरे यज्ञे मा पुनीतां देवमन्मभे अग्ने रक्षये पुनाहिमा तेन देवा अपुनत तेनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे शपावमानेरध्येते सर्वकं सबोधमस्नाति सदिदं मातरिश्वना पावमानेर्याध्येते तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्य यनेः सुदुःखाहि वयस्वतेः त्रिभिस्सम्भगोरसः ब्राह्मणे समृतकं हितं पावमानेऽर्तिसन्तुनः इमं लोकमथोमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्य यनेः सुदुःखाहि घृतश्च्युतः त्रिभिस्सम्भगोरसः ब्राह्मणे समृतकं हितं तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सदोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सोमा पुनादो सोमस्वस्यावरुणः समीच्य यमराजा प्रभृणाभे पुनातु मा तद्वेदामूर्तयन् च पुनादो भोद्भवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं सन्नास्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः.
पन्नदतीत्यपन्नादति भवति तस्मात् मनुष्याः सर्वां वाचं वदन्ति आग्नेयं कृष्णग्रीवमिति कृष्णाग्रीवं येति लभेत सौम्यं पभ्रं जोगामयावीति जोग आमयावी अग्निं वै एतस्य शरीरं गच्छति सोमं रसः यस्याज्योग आमयति अग्नेः शरीरं निष्क्रीणातीति क्रीणाति सोमात् रसम् उत यदि इता सुरिदित भवति जीवति एव सौम्यं बभ्रं येति लभेत आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं प्रजाकामयिति प्रजाकामः सोमः वै रेतोधा इति रेतः अग्निः प्रजानामिति प्रजानां प्रजनयितेति प्रजनयिता सोमः एव अस्मै रेतः दधाति प्रजामिति प्रजां प्रेति जनयति विन्दते प्रजामिति प्रजाम् आग्नेयं कृष्णग्रीवमिति कृष्ण केति लभेत सौम्यं बभ्रं यः ब्राह्मणः विद्याम् अनोच्चेत्यनो उच्यन विरोचेतेति विरोचेत यद् आग्नेयः भवति तेजः एव अस्मिन् तेन दधाति यत् सौम्यः ब्रह्म वर्चसं तेन कृष्णग्रीव इति कृष्णग्रीवः आग्नेयः भवति एव अस्मात् अवेदि अन्ति श्वेतः एव अस्मिन् दधाति बभ्रः सौम्यः भवति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव अस्मिन् त्रिशिं दधाति आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं येति लभेत सौम्यं बभ्रम् आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं प्रोधायामिति पुराधायां कर्धमानः आग्नेयः वै ब्राह्मणः अभितः सौम्यम् आग्नेयो भवतः एव ब्रह्मणा उभयतः राष्ट्रं परिति गृह्णाति एकधेत्येकधा समावृङ्क्त इति सम् आवृङ्क्ते पुरः एनं दधते देवासुरा इति देव असुराः येषु लोकेषु सा तं स्वायै देवतायै येते अलभत ततः वै सः मान् लोकान् अभेदे अजयत् वैष्णवं वामनं येति लभेत स्वर्धमानः विष्णुः एव भूत्वा इमान् लोकान् अभेदे जयति विषम इति वि येति लभेत विषमा इति वि समाः इव हि इमे लोकाः समृद्ध्या इति समृद्ध्यै इन्द्राय मन्युमद इति मन्युमते मनस्पते ललामं प्रासृङ्गं येति संग्राम इति संग्रामे संयत्त इति संयत्ते इन्द्रियेण वै मन्युना मनसा संग्रामं जयति इन्द्रं एव मन्युमन्तमिति मन्युमन्तं मनस्वन्तं स्वेन भागधेयेनेति भागधेयेन वेति धावति सः एव अस्मिन् इन्द्रियं मन्युं मनः दधाति जयति तं संग्राममिति संग्रामम् इन्द्राय मरुत्वते वृष्णिसख्यमिति वृष्णिसख्यम् ग्रामकाम इति ग्रामकामः इन्द्रं एव मरुत्वन्तं स्वेन भागधेयेनेति ध्येयेन वेति धावति सः एव अस्मै सजातानिति स जातान् प्रेति यच्छति ग्रामे एव भवति यद् ऋषभः तेन यद् वृष्णिः तेन मारुतः समृद्ध्या इति समृद्ध्यै पश्चात् वृष्णिसख्य इति वृष्णिसख्यः पश्चादन्ववसायिनीमिति पश्चात् अन्ववसायिनीम् एव
विषं करोति सौम्यं बभ्रं यदि लभेत अन्नकाम इत्यन्नकामः सौम्यं वै अन्नं सोमं एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति एव अस्मै अन्नं प्रेति यच्छति अन्नादैत्यन्नादः एव भवति बभ्रुः भवति एतत् वै अन्नस्य रूपं समृद्ध्या इति समृद्धिः सौम्यं बभ्रं एति लभेत यम् अलं राज्याय सन्तं राज्यं न मे एते सौम्यं वै राज्यं सोमं एव स्वेन भागधेयेनेति भागधेयेन धावति सः एव अस्मै राज्यं प्रेति यच्छति उपेति येनं राज्यं नमति बभ्रुः भवति एतत् वै सोमस्य रूपं समृद्ध्या इति समृद्ध्यै इन्द्राय वृत्रतुर इति वृत्रतुरे ललामं प्रासृङ्गम् एति लभेत गतश्रीरिति गतश्रीः प्रतिष्ठा काम इति प्रतिष्ठा कामः एव वृत्रं तीर्त्वा प्रतिष्ठामिति प्रतिष्ठां गच्छति इन्द्राय अभिमाति घ्न इत्यभिमाति घ्ने ललामं प्रासृङ्गम् एति लभेत यः पाप्मना गृहीतः स्यात् पाप्मा वै अभिमातिरित्यभि इन्द्रं एव अभिमाति हनमित्यभिमाति हनं स्वेन भागधेयेन उपेति धावति सः एव अस्मात् पाप्मानम् अभिमातिं प्रेति नुदते इन्द्राय वज्रिणे ललामं प्रासृङ्गम् यदि लभेत यम् अलं राज्याय सन्तं राज्यं न उपनमेदित्युपनमेत् इन्द्रं एव वज्रिणं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै प्रेति यच्छति सः येनं वज्रः भूत्यै इन्धे उपेति येनं राज्यं नमति ललामः प्रासृङ्गः भवति एतद् वै वज्रस्य रूपं समृद्ध्या इति समृद्ध्यै असौ आदित्यः वीति अरोचत तस्मै देवाः प्रायश्चित्तम् ऐच्छन् तस्मै एताम् वृषभां यदि अलभन्त रजम अदधोः यः ब्रह्मवर्चसकामैति ब्रह्मवर्चसकामः स्यात् तस्मै एतां दश ऋषभामिति दश ऋषभां एति लभेत अमुम् एव आदित्यं स्वेन भागधेयेनेति भागधेयेन उपेति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं ददाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति प्रातः त्रीन् ललामान् एति लभेत ग्रीष्मे मध्यन्दिने त्रीन् सिधिपृष्ठानिति सिधिपृष्ठान् शरदि अपराह्न इत्यपराह्ने त्रीन् शिवारानिति शितिवारान् त्रीणि वै आदित्यस्य वसन्ता प्रातः ग्रीष्मे मध्यन्दिने शरदि अपराह्न इत्यपराह्ने यावन्ति एव तेजागुंसितानि वृन्धे त्रयस्त्रय इति त्रया त्रया इति लभ्यन्ते अभिपूर्वमित्यभिपूर्वम् एव अस्मिन् तेजः दधाति संवत्सरमिति संवत्सरं पर्यालभ्यन्त इति परि आलभ्यन्ते संवत्सर इति संवत्सरः वै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य प्रदातेति प्रदाता संवत्सर इति संवत्सरः एव अस्मै ब्रह्मवर्चसमिति ब्रह्मवर्चसं प्रेति यच्छति ब्रह्मवर्चसेति ब्रह्मवर्चसे एव भवति संवत्सरस्येति संवत्सरस्य परस्तात् प्राजापत्यमिति प्राजापत्यं
कद्रं येते लभेत प्रजापतिरिति प्रजापतिः सर्वाः देवतासो एव बिभीयाद् दुश्चर्मेति दुःचर्मा भविष्यामि इति सोमा पौष्णमिति सोमा पौष्णं श्यामं येति लभेत सौम्यः वै देवतया पुरुषः पशवः स्वया एव अस्मै देवतया पशुभिरिति पशुभिः त्वचं करोति न दुश्चर्मेति दुः भवति देवाः च वै यमः च अस्मिन् अस्पर्धन्ता सह यमः देवानाम् इन्द्रियं वीर्यम् अयुवत तत् यमस्य ते देवाः अमन्यन्त यमः वै इदम् अभूत् यद् वयं स्मः इति प्रजापतिम् उपेति स्वायेतौ प्रजापतिरिति प्रजापतिः आत्मनः उक्षवसावित्युक्षवसौ निरिति अमिमीत ते देवाः वैष्णावरुणीमिति वैष्णावरुणीं वसां एते अलभन्त ऐन्द्रम् उक्षाणम् वरुणेन एव विष्णुना यज्ञेन प्रेति अनुदन्त ऐन्द्रेण एव अस्य इन्द्रियम् अवृञ्जत यः भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानः वैष्णावरुणीमिति वैष्णावरुणीं वसां एते उक्षाणं वरुणेन एव भ्रातृव्यं ग्राहयित्वा विष्णुना यज्ञेन प्रेति ऐन्द्रेण एव अस्य इन्द्रियं वृङ्क्ते भवति आत्मना परेति अस्य भ्रातृव्यः भवति इन्द्रः वृत्रम् अहन्नेतं वृत्रः हतः षोडशभिरिति षोडशभिः भोगैः असिनात् तस्य वृत्रस्य श्रीरषतः गावः उदिति आयन्नताः वैदेह्यः अभवन् तासां वृषभः जघने अनो उदिति ऐते तं इन्द्रः अजायत सः अमन्यत यः वै इमम् आलभेतेत्या आलभेतमुच्येत अस्मात् सः आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं येति अलभत ऐन्द्रं प्रभं तस्य अग्निः एव स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः षोडशधा वृत्रस्य भोगान् अपीति अदहत् ऐन्द्रेण इन्द्रियम् आत्मन् अधत्त यः पाप्मना गृहीतः स्यात् सः आग्नेयं कृष्णग्रीवमिति कृष्णग्रीवं येति लभेत ऐन्द्रं वृषभम् अग्निः एव अस्य स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः पाप्मानम् अपीति ऐन्द्रेण इन्द्रियम् आत्मन् धत्ते मुच्यते पाप्मनः भवति एव द्यावा पृथिव्यां धेनुं येति जोगवरुद्ध इति जोग अवरुद्धः अनयोः अप्रतिष्ठित इत्यप्रतिष्ठितः अथ एषः जोग अपरुद्ध इत्यपरुद्धः पृथिवी इति द्यावा पृथिवी एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते इति एव एनं प्रतिष्ठामिति प्रतिष्ठां गमयतः प्रतीति एव तिष्ठति पर्यारिणी पर्यारी इव हि एतस्य राष्ट्रं यः जोगवरुद्ध इति जोग अपरुद्धः समृद्ध्या इति समृद्ध्यै वायव्यं वत्सं येति लभेत वायुः वै अनयोः वत्सः वै एतस्मै लोकाः अपशुष्का इत्यपशुष्काः विट् अपशुष्के त्यपशुष्का अथ एषः जोग अपरुद्ध इत्यपरुद्धः वायुं
एवास्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव विषं प्रेति धावयति प्रेति अस्मै इमे लोकाः स्नुवन्ति वीट उपेति तिष्ठते इन्द्रः वलस्य बिलम् अपेति और्नोत् सः यः उत्तम इत्युत्तमः पशुः आसीत् तं पृष्ठं प्रदेति सङ्गृह्येति संगृह्य उदिते अक्षितत् तं सहस्रं पशवः अनुदिते आयन् सः उन्नत इत्युतो नतः अभवत् यः पशुकाम इति पशुकामः स्यात् सः एतम् ऐन्द्रम् उन्नतमित्युतो नतम् इति लभेत इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति सः एव अस्मै पशून् प्रेति यच्छति पशुमान् इति पशुमान् एव भवति उन्नत इत्युतो नतः लक्ष्मी यत् उन्नत इत्युतो नतः लक्ष्म्या एव पशून् अवेति रुन्धे यदा सहस्रं पशून् प्राप्नुयादिति प्राप्नुयात् अथ वैष्णवं वामनं यदि लभेत एतस्मिन् वै तत् सहस्रम् अधिते अस्मात् एषः वामनः समीशित इति साम् ईशितः पशुभ्य इति पशुभ्यः एव प्रजातेभ्य इति प्रजातेभ्यः तिष्ठामिति प्रतिष्ठां दधाति कः अर्हति सहस्रं पशून् प्राप्तुमिति प्राप्तुम् इति अहोरात्राणि रात्राणि एव सम्पाद्येति सम्पाद्य इति लभेत पशवः वै अहोरात्राणि रात्राणि पशून् एव निधि प्राजातान् प्रतिष्ठामिति प्रतिष्ठां गमयति ओषधीभ्य इत्यौषधीभ्यः वेहतमुयेति लभेत प्रजाकाम इति प्रजाकामः ओषधयः वै एतम् प्रजाया इति प्रजायै परिति यः अलम् प्रजाया इति प्रजायै सल्न प्रजामिति प्रजाम्न ओषधयः खलु वै एतस्यै सोतम् अपेति घ्नन्ति या वेहत् ओषधीः एव स्वेन भागधेयेनेति भागधेयेन उपेति ताः एव अस्मै स्वात् योनेः प्रजामिति प्रजां प्रेति जनयन्ति विन्दते ஓம் ஸ்ரீ மகாலட்சுமியே நமஹ. தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே விஸ்வக்சேன ஆராதனை சுத்தி புண்ணியாவாஜனம் ரக்ஷா பூஜை ரக்ஷாபந்தன கைங்கரியத்தை செவித்தோம். இதோ இப்பொழுது மகாசங்கல்பம் கன்யாதானம் மகாசங்கல்பம் கன்யாதானம் கைங்கரியங்களை நாம் இப்பொழுது சேவிக்க இருக்கிறோம். இன்று பீஷ்ம அஷ்டமி, அதாவது சனிக்கிழமை மாசி மாதம் விசேஷமான நன்னாளிலே தாயாருடைய திருக்கல்யாண மகோத்சவத்தை நேரடி ஒளிபரப்பில் செவித்துக் கொண்டிருக்கிறோம். கரலம் தராலலம் புரஸ்தாஜ்வாலம் ஜல புரஸ்தாஜ்வால தேரு விஜாச்சல காலக்கூட்டம் அமரஸ்துதிவாத மோதநிக்னே கிரிசஸ்தன்னிப பௌ பவத்ரியார்த்தம். முதலாக க்ஷீரசாகர மதனத்தை செய்யும் பொழுது காலக்கூட்ட விஷமானது வந்தது. அதை அந்த கைலாசத்தில் உள்ள சிவபெருமான் எடுத்துக்கொண்டான். அதன் பிறகு பிரளய அக்னி போல் வெளியில் வந்ததாம் அது. அப்பொழுது தேவர்கள் செய்த ஸ்தோத்திரங்களினால் பிரசன்னமான பரமசிவன் உன்னை மகிழச் செய்து அந்த ஆலகால விஷத்தை பருகினான் என்று கூறப்படுகிறது. தேவர்களும் அசுரர்களும் மறுபடியும் பார்க்கடலை கடைந்த பொழுது முதலில் காமதேனு என்ற சிறப்பு பசுவும், ஓ தேவா, அந்த காமதேனு பசுவை ரிஷிகளுக்கு வழங்கினாய். அதன் பின் உச்சைஸ்வரம் என்னும் குதிரை, ஐராவதம் என்னும் யானை,
சிறப்புடன் விளங்கும் யானை, திவ்ய மங்களகரமான கல்பவருஷம், அழகான தேவகன்னிகைகளான அப்சரசுகள் அனைவரும் கூட ஆவிர்பவித்தனர். அப்பொழுது அந்த தாயார் கூட ஆவிர்பவித்தாள் என்றும் கூறப்படுகிறது. அந்த சந்திர राजाम् आपः वै ओषधयः पुरुषः आपः एव अस्मै असतः सत् ददति तस्मात् आहुयः च एवं वेदायः च न आपः तु वा असतः सत् ददति इति ऐन्द्रीं सूतवसामिति सूत येति लभेत भूतिकाम इति भूतिकामः अजातः वै एषः यः अलं भूच्येसन् भूतिं न प्राप्नोतीति प्राप्नोति इन्द्रं खलु वै एषा सूत्वा वसा अभवत् इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन वेति धावति सा एव येनं भूतिं गमयति भवति एव यं सूत्वा वसा स्यात् तम् ऐन्द्रम् एव लभेत एतद् वा तत् इन्द्रियं साक्षादिति साक्षात् एव इन्द्रियम् अवेति रुन्धेः ऐन्द्राग्नमित्यैन्द्र अग्नं पुनरुत्सृष्टमिति पुनः उत्सृष्टं येति लभेत यः येति तृतीया आते पुरुषात् सोमं न पिबेत् विच्छिन्न इति विच्छिन्नः वै एतस्य सोमपीठ इति सोमपीठः यः ब्राह्मणः सन् येति तृतीया आत् पुरुषात् सोमं न पिबेत् इति इन्द्र अग्नि एव सेन भागधेयेनेति भागधेयेन वेति धावति तौ एव अस्मै सोमपीठमिति सोमपीठं प्रेति यक्षतः उपेति येनं सोमपीठ इति सोमपीठः नमतीयते ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमपीठः इन्द्रियम् एव सोमपीठमिति सोमपीठम् अवेति रुन्धेः यत् आग्नेयः भवति आग्नेयः वै ब्राह्मणः स्वाम् एव देवता समिति तनोति पुनरुत्सृष्ट इति पुनः उत्सृष्टः भवति पुनरुत्सृष्ट इति पुनः उत्सृष्टः इव हि हेतस्य सोमपीठ इति सोमपीठः समृद्ध्या इति समृद्ध्यै ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यं तु परं येति लभेत नित्यभिचरन् ब्रह्मणः पतिम् एव सेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव येति मृच्छति ताजग आर्तिं येति रक्षति तु परः भवति क्षुरभवति क्षुराभवैः वै एषा लक्ष्मी यत् तु परः समृद्ध्या इति समृद्ध्यैः स्यः योगः भवति वज्रः वै स्यः वज्रम् एव अस्मैः
प्रेति हरति शरमयमिति शरामयं बर्हिः ददाति एवायेनं वैभेदकः युद्मः भिनत्ति एवायेनं बार्हस्पत्यं श्रुतिपृष्ठमिति श्रुतिपृष्ठं एते लभेत ग्रामकाम इति ग्रामकामः यः कामयेत पृष्ठं समानानां याहम् इति बृहस्पतिः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव येनं पृष्ठं समानानां करोति ग्रामी एव भवति श्रुतिपृष्ठ इति श्रुतिपृष्ठः भवति बृहस्पत्यः हि एषः देवतया समृद्ध्या इति संरध्यैः पौष्णं श्यामं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै पूषा पूषणं एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति श्यामः भवति एतद् वै अन्नस्य रूपं समृद्ध्या इति संरध्यैः मारुतं वृष्णिं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति वृष्णिः भवति एतद् वै अन्नस्य रूपं समृद्ध्या इति संरध्यैः ऐन्द्रम् अरुणं येति लभेत इन्द्रियकाम इति इन्द्रियकामः इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियं दधाति इन्द्रियावि एव भवति अरुणः भ्रूमानिति भ्रूमाने भवति एतदेवै इन्द्रस्य रूपं समृद्ध्या इति संरध्यैः सावित्रम् उपध्वस्तमित्युपध्वस्तं येति लभेत शनिकाम इति शनिकामः सविता वै प्रसवानामिति प्रसवानाम् ईशेः सवितारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै शनैं प्रेति सुवति दानगामा इति दानगामाः अस्मै प्रजा इति प्रजाः भवन्ति उपध्वस्त इत्युपध्वस्तः भवति सावित्रः हि एषः देवतया समृद्ध्या इति संरध्यैः वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति बहुरूप इति बहुरूपः भवति बहुरूपमिति बहुरूपं हि अन्नं समृद्ध्या इति संरध्यैः वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातान् इति सजातान् प्रेति यच्छन्ति एव भवति बहुरूप इति बहुरूपः भवति बहुदेवत्य इति बहुदेवत्याः हि एषः समृद्ध्या इति समृद्धैः प्राजापत्यमिति प्राजापत्यं गोपरं येति लभेत यस्य अनाज्ञातमित्यनाज्ञातम् इवाज्योग आमयेते प्राजापत्य इति प्राजापत्यः वै पुरुषः प्रजापतिरिति प्रजापतिः खलु वै तस्य वेद यस्य अनाज्ञा
ज्ञातम् इवाज्योग आमयति प्रजापतिमिति प्रजापतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव येनम् तस्मात् सामात् मुञ्चति तु परः भवति प्राजापत्य इति प्राजापत्यः हि एषः देवतया समृद्ध्या इति वषट्कार इति वषट्कारः वै गायत्र्यै शिरः अच्छिनते तस्यै रसः परेति अपदते ताम् बृहस्पतिः उपेति अगृह्णाति सा श्रुतिपृष्ठेति श्रुतिपृष्ठा वसा अभवते द्वितीयं परावदति परा अवदते तं मित्रावरुणाविधि मित्रावरुणौ उपेति अगृह्णीता द्विरूपेति द्विरूपा वसा अभवते यः तृतीयः परावदति परा अवदते तं विश्वे देवाः उपेति अगृह्णन् सा बहुरूपेति बहुरूपा वसा अभवते यः चतुर्थः परावदति परा अपदते सः पृथिवीं प्रेति अविदते तं बृहस्पतिः अभीति अगृह्णात् अस्तु एव अयं भोगाय इति सः उक्षवस इत्युक्षवसः समिति अभवते यते लोहितं परापदति परा अपदते रुद्रः उपेति अगृह्णात् सा रौद्री रोहिणी वसा अभवते बृहस्पत्यां श्रुतिपृष्ठामिति श्रुतिपृष्ठां येति लभेत ब्रह्मवर्चसा कामयति ब्रह्मवर्चसा कामः बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसौ तदाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति छन्दसा वै एषः रसः यते वसा रसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसौ छन्दसाम् एव रसेन रसौ ब्रह्मवर्चसमिति ब्रह्मवर्चसौ अवेति रुन्धे मैत्रावरुणीमिति मैत्रावरुणीं द्विरूपामिति द्विरूपा एति लभेत वृष्टिकाम इति वृष्टिकामः मैत्रं वै वारुणी रात्रिः अहोरात्राभ्यामित्यारात्राभ्यां खलु वै पर्जन्या वर्षति मित्रावरुणामिति मित्रावरुणो एव सेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्यारात्राभ्यां पर्जन्यं वर्षयतः छन्दसां वै एषः रसायते वसा रसः इव खलु वै वृष्टिः छन्दसाम् एव रसेन रसं वृष्टिम् अवेति रुन्धेः मैत्रावरुणीमिति मैत्रावरुणी மகாலட்சுமியை நமஹ. தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே அக்னி பிரதிஷ்டை ஹோமத்தை செவித்தோம். இப்பொழுது மாங்கல்ய பூஜை செவித்துக் கொண்டிருக்கிறோம். மாங்கல்யங்களை சுத்தப்படுத்தி மஞ்சள் நீரால் அதற்கு அபிஷேகம் செய்து அதன் பிறகு மஞ்சள் குங்குமம் புஷ்பங்கள் வைத்து பூஜை செய்ய உள்ளார் அர்ச்சக சுவாமி. ஓ ஜெகதீஸ்வரா, இதன் பிறகு உன் மீது பக்தி கொண்ட மிகவும் அழகான சௌந்தரியமான லக்ஷ்மி தேவி உத்பவித்து மிகவும் அழகான அழகுடன் இருக்கும் அவளுடைய அழகை பார்த்து அனைத்து உலகுக்கும் அவள் மேல் ஈர்க்கப்பட்டாளாம். உனக்கே மனதை அர்ப்பணித்த ஸ்ரீ லக்ஷ்மிக்கு தேவேந்திரன் மணிபீடம் அர்ப்பித்தான். பிறகு அனைவரும் கொணர்ந்த அனைத்து விதமான அபிஷேக திரவியங்களால் வேத கோஷங்கள் முழங்க அவளை அபிஷேகித்தனர். அதன் பிறகு அழகு உருவமான உன் கடைக்கண் பார்வை அபிஷேக ஜலத்துடன் சேர்ந்து அவள் மீது கொடி போல் பிரவர்த்தி கொண்டிருக்கின்ற அந்த தேவர்கள் எல்லாரும் கூட வைரம், காது குண்டலங்கள், கழுத்து ஆபரணங்கள் போன்ற நகைகள் அணிவித்து பச்சையான பட்டுப்புடவை அவளுக்கு அலங்காரம் செய்தனராம். தும்பிகள் எழுப்பும் ஒலிகளால் நிரம்பிய சுயம்வர மாலையை கரங்களில் ஏந்தி குசகும்பாரம் ஏதுமில்லாமல் புன்முறுவலுடன் பாத பத்மங்களுடன் மனோகரமாய் சலங்கை ஒலி முழங்க
வெட்கத்துடன் அந்த லக்ஷ்மி தேவியே உன்னிடம் வந்துள்ளாள். அப்படிப்பட்ட அந்த லக்ஷ்மி தேவி இதோ இங்கே திருச்சானூரிலே பத்மாவதியாக கொலுவீற்றிருந்து பக்தர்களை அருள் பாலித்துக் கொண்டிருக்கிறாள். அந்த தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே இதோ மாங்கல்யங்களுக்கு பூஜை நடைபெற்று கொண்டிருக்கிறது. ஷோடச உபசாரங்கள் செய்து அந்த தாயாருடைய மாங்கல்யங்களுக்கு பூஜை நடத்தப்படுகிறது. அதேபோல் இங்கே 3 தேவர்களும் நற்குணங்கள் நிறைந்தவர்களே ஆயினும் அவர்களாக மக்ரோதாதி தோஷங்கள் இல்லாதவர்கள் இருந்தாலும் அனைவரையும் விட்டு சர்வஜன் சர்வாத்மனும் ஆன அந்த கண்டத்திலே மகாலட்சுமி கழுத்திலே திவ்ய மாலையை அந்த எம்பெருமான் ஸ்ரீனிவாசனுக்கு போட்டு இதோ இப்பொழுது மாங்கல்ய தாரணம் நடைபெற உள்ளது. அந்த மாங்கல்யங்களை நாமும் செவிக்கலாம். லக்ஷ்மி ரமண கோவிந்தா கோவிந்தா என்று धावति सा एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मा वर्चस श्रेयो वसीयायत् सम्भूतं भूतं त्रित्रकेतुप्रभानाभासम्भारे ज्योतिष्मागस्तेजस्वानादवद्यस्तवन्नभितवन् राजमानस्तभनस्तभमानः कल्याणाः. శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని.
ब्रह्मवर्चसीति ब्रह्मा वर्चसी एव भवति वसं वै एषः चरति यद् वृक्षावसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मा वर्चसं वसेन एवावसं ब्रह्मवर्चसमिति ब्रह्मा वर्चसम् अवेति रुन्धेः रौद्रीं रोहिणीं येति लभेत अभिचरन्नित्यभिचरन्ने रुद्राम् एव स्वेन भागधेयेनेति भागधेयेन वेति धावति तस्मै एव येनं येति पृच्छति ताजगे आत्युः येति ऋच्छति रोहिणी भवति रौद्रीः एषा देवतया समृद्ध्या इति समृद्धिः स्व्यः यूपः भवति वज्रः वै स्व्यः वज्रम् एव अस्मै प्रेति हरति सरमयमिति सरमयं बर्हिः शृणाति एव येनं वै भीतकः इत्मः भिनत्ति एव येनम् असौ आदित्यः नावीति अरोचतारस्मैः देवाः प्रायश्चिद्यम् ऐच्छन्ने तस्मै एतां सौरीं श्वेतां वसां येति अलभन्ता तया एव अस्मिन् ऋतं ददतो यः ब्रह्मवर्चसकामहिति ब्रह्मवर्चस कामः स्यात् तस्मै एतां सौरीं श्वेतां वसां येति लभेत अमुम् एव आदित्यं स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं ददाति ब्रह्मवर्चसेति ब्रह्मवर्चसी एव भवति वैलवः यूपः भवति असौ वै आदित्यः यतः अजायत ततः निर्वः उदिति अधिष्ठते स योनिति स योनि एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धेः ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमिति बभ्रुकर्णीं येति लभेत अभिचरन्नित्यभिचरन्ने वारुणं दशकपालमिति दशकपालं पुरस्ताः तेन मपेते वरुणेन एव भ्रातृव्यं गायित्वा ब्रह्मणा श्रुतेः बभ्रुकर्णीति बभ्रुकर्णी भवति एतद् वै ब्रह्मणः रूपं समृद्ध्या इति संरचतेः स्याः यूपः भवति वज्रः वै स्याः वज्रम् एव अस्मै प्रेति हरति शरमयमिति शरमयं बर्हिः शृणाति एव येनं वै भीतकः इत्मः भिनत्ति एव येनं वैष्णवं वामनं येति लभेत यज्ञः न उपगमेदित्युपगमे एते विष्णुः वै यज्ञः विष्णुः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति स एव अस्मै यज्ञं वेति यच्छति उपेति येनं यज्ञः मदि वामनः भवति वैष्णवः हि एषः देवतया समृद्ध्या इति समृद्धिः त्वाष्ट्रं वडवं येति लभेत पशुकामहिति पशुकामः त्वष्टाः वै पशूनां मिथुनानां प्रजनयितेति प्रजनयिता त्वष्टारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै पशूने मिथुनाने प्रेति जनयति प्रजेति प्राजाहि वै एतस्मिन् बसवः प्रविष्टाः इति प्राविष्टाः अथ एषः पुमान् सन् बलवः साक्षादिति साक्षात् एव प्रजामिति प्राजां पशून् अवेति रुन्धेः मैत्रं श्वेतं येति लभेत सुकामगिति पशुकामः ग्रामैति संग्रामे संयत्तगिति संयत्तेः समयकामैति समयकामः मित्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव येनं मित्रेण समिति नयति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणिरेव प्राणां दीक्षामवरुन्धे पूर्णा
पूर्णाहुतिमुक्तवाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ